वात्सल्यादिगुणोज्ज्वला भगवती वन्दे जगन्मातरम्। कृष्णाकाव्यर्यो मध्यदेशे समस्त देवता ब्राह्मण हरिहरिसनिधौ अस्मिन्नुत्तमानि व्यवहारिका प्रभवादि षष्ठी संवत्सराणां मध्ये क्रोधिनाम संवत्सरे दक्षिणायणे ग्रीष्म ऋतौ आषाढमासे बहुलपक्षे एकादश्यां रोहिणी नक्षत्रयुक्तायां अम्यवासरायुक्तायां राजाराष्ट्र अभिवर्धड्डं लोकक्षेमाभिवर्धड्डं अस्य यजमानस्य మీ పేరు గోత్రం అనుకోండి సార్ గోత్రస్య నామధేయస్య పత్ని సమేతస్య పుత్రస్య సపుత్రకస్య సబాంధకస్య క్షేమ స్థైర్య ధైర్య వీర్య విజయ హభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివర్ధడ్డం सकल कार्य अनुकूल सिद्धर्थम पद्मावती समेत श्री श्रीनिवास स्वामिनः कल्याणोत्सव आचार्य मुखेन अद्य करिष्ये। गोविंद लक्ष्मी रमण गोविंद।
क्रतो गुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तर ब्रह्मते न पुनीमहे उभाभ्य अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयग्स्यामपतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेन शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतापरि यज्ञियेमा पुनीताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतगं रसं सर्पगं सपूतमश्नाति सदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सत्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सहमा पुनातु सोमः स्वस्त्या वरुणः समीच्या यमो राजा अप्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 शुक्रमृतमायुष्पो आयुर्मे पाहि देवस्य त्वा सवेतः प्रासावेश्विनो बाहुभ्यां पोष्णो हस्ताभ्यामाददे इमामगृभ्नं रशनामृतस्य पूर्व आयोषि विदधे कव्या सानोः अस्मिन् सुतः बभूवरुतस्य सामं सरमारपन्ते अभिधासि भुवानमसि यन्तासि धर्ता सत्त्वमग्निं वैश्वानरज्ञ सप्राधसङ्गच्छ स्वाहा कृतस्वगात्वा देवेभ्यः प्रजापतये ब्रह्मण्यश्वं भन्स्यामि देवेभ्यः प्रजापतये तेनाराध्यासम् सम्बाधानदेवेभ्यः प्रजापतये तेनाराध्निः प्रजापतये त्वाजुष्टं प्रोक्षामीन्द्राग्निभ्यां त्वाजुष्टं प्रोक्षामि सर्वेभ्यस्त्वा देवेभ्यो जुष्टं प्रोक्षामि विश्वे प्रजापतये त्वाजुष्टं प्रोक्षामीन्द्राग्निभ्यां त्वाजुष्टं प्रोक्षामि वायवे त्वाजुष्टं प्रोक्षामि विश्वेभ्यस्त्वा देवेभ्यो जुष्टं प्रोक्षामि सर्वेभ्यस्त्वा देवेभ्यो जुष्टं प्रोक्षामि यो अर्वन्तं जिघ्रा अज्ञासदितमभ्यामेति वरुणः परोमर्तः परश्वा अग्नये स्वाहा सोमाय स्वाहा पामोदाय स्वाहा सवित्रे स्वाहा वायवे स्वाहा विष्णवे स्वाहा इन्द्राय स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा
हिंकाराय स्वाहा हिंग्रदाय स्वाहा क्रंदते स्वाहा वक्रंदाय स्वाहा क्रोधते स्वाहा प्रप्रोधाय स्वाहा गंधाय स्वाहा घ्रादाय स्वाहा निवेष्टाय स्वाहोपविष्टाय स्वाहा संदेदाय स्वाहा वल्गदे स्वाहा आशेनाय स्वाहा शयानाय स्वाहा स्वपते स्वाहा जाग्रते स्वाहा पूजाते स्वाहा प्रबुद्धाय स्वाहा विजृंभमाणाय स्वाहा विचित्ताय स्वाहा पूजते स्वाहा प्रबुद्धाय स्वाहा विजृंभमाणाय स्वाहा विचित्ताय स्वाहा सद्ग्रहाणाय स्वाहोपस्थिताय स्वाहा यानाय स्वाहा प्रायाणाय स्वाहा यते स्वाहा धावते स्वाहोद्रावाय स्वाहोद्धृताय स्वाहा शोकाराय स्वाहा शोकृताय स्वाहा निषण्णाय स्वाहोद्धताय स्वाहा जवाय स्वाहा बलाय स्वाहा विवर्तमानाय स्वाहा विवर्ताय स्वाहा विधोन्वानाय स्वाहा विधोताय स्वाहा शुश्रूषमाणाय स्वाहा शृण्वते स्वाहा येक्षमाणाय स्वाहा अक्षिताय स्वाहा वेक्षिताय स्वाहा निमेषाय स्वाहा यदद्य तस्मै स्वाहा यत्पिबति तस्मै स्वाहा यन्मोत्रं करोति तस्मै स्वाहा कुर्वते स्वाहा कृताय स्वाहा हिरण्यपानिमोदये सवितारमुपह्वये स चेत्ता देवता पदम् देवस्य चेततो महेन्द्रसा वितुर्हवामहे सोमतिज्ञ सत्यराधसम् सुष्ठुतिज्ञ सोमते वृधो रातिज्ञ स वितुरे महे प्रदेवाय मदे विदे रातिज्ञ सत्पाद्यं महेशा वितारमुपह्वये आसवं देववेदये देवस्य सवितुर्मतिमा सवं विश्वदेव्यं धिया भगं मनामहे अग्निज्ञस्तोमेन बोधय समिधानो अमर्त्यं हव्या देवेषु नो दधत् सह व्यवालमर्त्य उषिग्धोतश्च नो हितः अग्निर्धिया समृण्वते तन्त्वा घृतस्नयि महे चित्राभानो स्वर्विदम् देवा आवीतये वः अग्निन्दूतं पुरोददेहव्यवाहमपब्रुवे देवा आसादयादिहा अजे जनो हि पावमानसौर्यं विधारे शक्मानापयाः गोजीरयारगृहमाणः पुरन्ध्या विभोर्मात्रा प्रभोः पित्राश्वासि हयोस्यत्योऽसि हयोस्यर्वासि सप्तेरसि वाज्यासि वृषासि नृमणासि ययोर्नामासि शिशुर्नामास्यादित्यानां पत्वान्विः देवा आशापालाय तन्देवेभ्योऽश्वं मेधाय प्रोक्षेतज्ञरक्षता इहरन्ते रिहरामता मिह धृतेरिह स्वधृते स्वाहा काय स्वाहा कस्मै स्वाहा कथमस्मै स्वाहा स्वाहा धिमधेताय स्वाहा मणप्रजापातये स्वाहा चित्तं विज्ञाताय आदित्ये स्वाहादित्ये मह्ये स्वाहादित्ये सुमृळिकायै स्वाहा सरस्वत्यै स्वाहा सरस्वत्यै पावकायै स्वाहा
सरस्वत्यै बृहत्यै स्वाहा पोष्णे स्वाहा पोष्णे प्रापथ्याय स्वाहा पोष्णे नरन्धेजाय स्वाहा त्वष्ट्रे स्वाहा त्वष्ट्रे तुरीपाय स्वाहा स्वाहा त्वष्ट्रे पुरुरूपाय स्वाहा त्वष्ट्रे स्वाहा त्वष्ट्रे तुरीपाय स्वाहा त्वष्ट्रे तुरीपाय स्वाहा त्वष्ट्रे पुरुरूपाय स्वाहा विष्णवे स्वाहा विष्णवे शुभिविष्टाय स्वाहा विश्वो देवस्य नेतुर्मर्तो पुरेतसख्यम् विश्वो राययेषोऽध्यद्यं नम्रणेत पुष्यसे स्वाहा ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसे जायतामस्ते राजन्याः जायताम् दोक्षे धेनुर्वोक्लानद्वानासस्तप्य पुरं धर्योषा विष्णोराधेष्ठा सभेयो युवास्य यजमानस्य वीरो जायताम् निकामेन पर्जन्यो वर्षतो फलावत्यो न ओषधयः पच्यन्ताम् योगक्षेमो नः कल्पताम् प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा चक्षुषे स्वाहा श्रोत्राय स्वाहा वाचे स्वाहा मनसे स्वाहा प्राच्ये दिशे स्वाहा वाच्ये दिशे स्वाहा दक्षिणाय दिशे स्वाहा वाच्ये दिशे स्वाहा प्रतीच्ये दिशे स्वाहा वाच्ये दिशे स्वाहोदीच्ये दिशे स्वाहा वाच्ये दिशे स्वाहा ऊर्ध्वाये दिशे स्वाहा वाच्ये दिशे स्वाहा वाच्ये दिशे स्वाहा वाच्ये दिशे स्वाहा अभ्य स्वाहा वार्भ्य स्वाहोदकाय स्वाहा तिष्ठन्तेभ्य स्वाहा स्रवन्तेभ्य स्वाहा स्यन्दमानाभ्य स्वाहा ओप्याभ्य स्वाहा सूद्याभ्य स्वाहा धार्याभ्य स्वाहा अर्णवाय स्वाहा समुद्राय स्वाहा शरीराय स्वाहा वाताय स्वाहा धूमाय स्वाहा भ्राय स्वाहा मेघाय स्वाहा विद्योतमानाय स्वाहा स्तनयते स्वाहा अवस्फोर्जते स्वाहा वर्षते स्वाहा अववर्षते स्वाहोग्रं वर्षते स्वाहा शीघ्रं वर्षते स्वाहोद्गृह्णते स्वाहोद्गृहीताय स्वाहा प्रश्नते स्वाहा शीकायते स्वाहा पृष्वाभ्य स्वाहा अक्रादुनेभ्य स्वाहा निहाराय स्वाहा अग्नये स्वाहा सोमाय स्वाहेन्द्राय स्वाहा पृथिव्यै स्वाहान्तरिक्षाय स्वाहा दिवे स्वाहा दिग्भ्य स्वाहा शाभ्य स्वाहोर्यै दिशे स्वाहार्वाच्ये दिशे स्वाहा नक्षत्रेभ्य स्वाहा नक्षत्रियेभ्य स्वाहा अहोरात्रेभ्य स्वाहा अर्धमासेभ्य स्वाहा मासेभ्य स्वाहा ऋतुभ्य स्वाहा अर्तवेभ्य स्वाहा संवत्सराय स्वाहा यावा पृथिवेभ्यः स्वाहा चन्द्राय स्वाहा सूर्याय स्वाहा रश्मिभ्य स्वाहा वसुभ्य स्वाहा रुद्रेभ्य स्वाहा आदित्येभ्य स्वाहा मरुद्भ्य स्वाहा विश्वेभ्यो देवेभ्य स्वाहा
मूलेभ्यः स्वाहा शाखाभ्यः स्वाहा वनस्पतिभ्यः स्वाहा पुष्पेभ्यः स्वाहा फलेभ्यः स्वाहोषधेभ्यः स्वाहा पृथिव्यै स्वाहा अन्तरिक्षाय स्वाहा दिवे स्वाहा सूर्याय स्वाहा चन्द्राय स्वाहा नक्षत्रेभ्यः स्वाहाभ्यः स्वाहोषधेभ्यः स्वाहा वनस्पतिभ्यः स्वाहा परिप्लवेभ्यः स्वाहा चराचरेभ्यः स्वाहा सरीसृपेभ्यः स्वाहा असवे स्वाहा वसवे स्वाहा विभुवे स्वाहा विवस्वते स्वाहा गणश्रिये स्वाहा गणपतये स्वाहा विभुवे स्वाहाधिपतये स्वाहा सोषाय स्वाहा सज्ञसर्पाय स्वाहा चन्द्राय स्वाहा ज्योतिषे स्वाहा मलम्लुचाय स्वाहा दिवापदयते स्वाहा मधवे स्वाहा माधवाय स्वाहा शुक्राय स्वाहा शुचाय स्वाहा नभसे स्वाहा नभस्याय स्वाहेषाय स्वाहोर्जाय स्वाहा सहसे स्वाहा सहस्याय स्वाहा तपसे स्वाहा तपस्याय स्वाहा अग्नहसस्पतये स्वाहा वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा स्वाहा मूर्ध्ने स्वाहा यश्विने स्वाहा अन्त्याय स्वाहा अन्त्यायनाय स्वाहा भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा आयुर्यज्ञेन कल्पदाज्ञ स्वाहा प्राणो यज्ञेन कल्पदाज्ञ स्वाहा पानो यज्ञेन कल्पदाज्ञ स्वाहा व्यानो यज्ञेन कल्पदाज्ञ स्वाहा उदानो यज्ञेन कल्पदाज्ञ स्वाहा समानो यज्ञेन कल्पदाज्ञ स्वाहा चक्षुर्यज्ञेन कल्पदाज्ञ स्वाहा श्रोत्रैः यज्ञेन कल्पदाज्ञ स्वाहा वाग्यज्ञेन कल्पदाज्ञ स्वाहा मनो यज्ञेन कल्पदाज्ञ स्वाहात्मा यज्ञेन कल्पदाज्ञ स्वाहा पृष्ठं यज्ञेन कल्पदाज्ञ स्वाहा ब्रह्म यज्ञेन कल्पदाज्ञ स्वाहा यज्ञेन कल्पदाज्ञ स्वाहा ज्योतिर्यज्ञेन कल्पदाज्ञ स्वाहा स्वर्यज्ञेन कल्पदाज्ञ स्वाहा एकस्मै स्वाहा द्वाभ्याज्ञ स्वाहा शताय स्वाहैक शताय स्वाहा योष्ट्यै स्वाहा स्वर्गाय स्वाहा
ब्रह्मा च मे बर्हिः च मे ॐ अग्निः च मे घर्मः च मे अर्कः च मे सूर्यः च मे प्राण इति प्राणः च मे अश्वमेध इत्यश्वमेधः च मे पृथिवी च मे अदितिः च मे दितिः च मे द्यौः च मे शक्वरीः अङ्गुलयः दिशः च मे यज्ञेन कल्पन्ताम् ऋक् च मे साम च मे स्तोमः च मे यजुः च मे दीक्षा च मे तपः च मे ऋतुः च मे व्रतं च मे अहोरात्रयोरित्यः रात्रयोः वृष्ट्या बृहद्रथन्तरे इति बृहत् रथन्तरे च मे यज्ञेन कल्पेता गर्भाः च मे वत्साः च मे त्र्यविरिति त्रि अविः च मे त्र्यवीति त्रि अवि च मे दित्यवाडिति दित्यवाट् च मे दित्यौहि च मे पञ्चाविरिति पञ्च अविः च मे पञ्चावीति पञ्च अवि च मे त्रिवत्स इति त्रिवत्सः च मे त्रिवत्सेति त्रिवत्सा च मे तुर्यवाडिति तुर्यवाट् च मे तुर्यौहि च मे पष्ठवादिति पष्ठवात् च मे पष्ठौहि च मे उक्षा च मे वशा च मे ऋषभः च मे वेहत् च मे अनड्वान् च मे धेनुः च मे आयुः यज्ञेन कल्पतां प्राण इति प्राणः यज्ञेन कल्पताम् अपान इत्यपानः यज्ञेन कल्पतां व्यान इति विअनः यज्ञेन कल्पतां चक्षुः यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनः यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञः यज्ञेन कल्पताम् एका च मे तिस्रः च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदशेति त्रयः दश च मे पञ्चदशेति पञ्चदश च मे सप्तदशेति सप्तदश च मे नवदशेति नवदश च मे एकविंशतिरित्येकविंशतिः च मे त्रयोविंशतिरिति त्रयः विंशतिः च मे पञ्चविंशतिरिति पञ्चविंशतिः च मे सप्तविंशतिरिति सप्तविंशतिः च मे नवविंशतिरिति नवविंशतिः च मे एकत्रिंशदित्येकत्रिंशत् च मे त्रयस्त्रिंशदिति त्रयः त्रिंशत् च मे चतस्रः च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिः च मे चतुर्विंशतिरिति चतुर्विंशतिः च मे अष्टाविंशतिरित्यष्टाविंशतिः च मे द्वात्रिंशत् च मे षट्त्रिंशदिति षट्त्रिंशत् च मे चत्वारिंशत् च मे चतुश्चत्वारिंशदिति चतुश्चत्वारिंशत् च मे अष्टाचत्वारिंशदित्यष्टाचत्वारिंशत् च मे वाजः च प्रसव इति प्रसवः च अपिज इत्यपिजः च क्रतुः च सुवः च मूर्धा च व्यश्निय इति वि अश्नियः च आन्त्यायनः च अन्त्यः च भौवनः च भुवनः च अधिपतिरित्यधिपतिः च वाजः नः सप्त प्रदिश इति प्रदिशः चतस्रः वा परावत इति परावतः वाजः नः विश्वैः देवैः धनसाताविति धनसातौ इह अवतु विश्वे अद्य मरुतः विश्वे ऊती विश्वे भवन्तु अग्नयः समिद्धा इति समिद्धः विश्वे नः देवाः अवसा एति गमन्तु विश्वम् अस्तु द्रविणं वाजः अस्मे इति वाजस्य प्रसवमिति प्रसवं देवाः रथैः यात हिरण्ययैः अग्निः इन्द्रः बृहस्पतिः मरुतः
सोमपीतय इति सोम पीतये वाजे वाज इति वाजे वाजे अवता वाजिनः नः धनेषु विप्राः अमृताः ऋतज्ञा इत्यर्ताज्ञाः अस्यामध्वः पिबता मादयध्वं तृप्ताः याता पथिभिरिति पथिभिः देवयानैरिति देवयानैः वाजः पुरस्तात् उत मध्यतः नः वाजः देवान् ऋतुभिरित्यऋतुभिः कल्पयाति वाजस्य हि प्रसव इति प्रसवः नन्नमीति विश्वाः आशाः वाजपतिरिति वाजापतिः भवेयम् पयः पृथिव्यां पयः ओषधीषु पयः दिवि अन्तरिक्षे पयः धां पयस्वतीः प्रदिश इति प्रादिशः सन्तु मह्यम् समिति मा आसृजामि पयसा घृतेन समिति मा आसृजामि अपः ओषधीभिरित्योषधीभिः सह अहं वाजं सनेयम् अग्ने नक्तोषासा समनसेति सा मनसा विरूपे इति विरूपे धापयेते इति शिशुम् एकम् समीची इति द्यावा क्षामा रुक्मः अन्तः वीति भाति देवाः अग्निं धारयन् द्रविणोदा इति द्रविणः दाः समुद्रः असि नभस्वान् आर्द्रदानुरित्यार्द्रदानुः शम्भूरिति शम्भूः मयो भूरिति मयः भूः अभीति मा आवाहि स्वाहा मारुतः असि मरुता गणः शम्भूरिति शम्भूः मयो भूरिति मयः भूः अभीति मा आवाहि स्वाहा अवस्युः असि दुवस्वान् शम्भूरिति शम्भूः मयो भूरिति मयः भूः अभीति मा आवाहि स्वाहा अग्निं युनज्मि शवसा घृतेन दिव्यं सुपर्णमिति सुपर्णम् वयसा बृहन्तम् तेन वयं पतेम ब्रध्नस्य विष्टपं सुवहारुहाणाः अधीति नाके उत्तम इत्युत तमे इमौ ते पक्षौ अजरौ पतत्रिणः याभ्यां रक्षागुंसि अपहगुंसीत्यपहगुंसि अग्ने ताभ्यां पतेम सुकृतामिति सुकृतां लोकं यत्र ऋषयः प्रथमजा इति प्रथमजाः ये पुराणाः चित् असि समुद्रयो निरिति समुद्रयोनिः इन्दुः दक्षः श्येनः ऋतावेत्यर्ता वा हिरण्यपक्ष इति हिरण्यपक्षः शकुनः भुरन्युः महान् सधस्थ इति सधस्थे ध्रुवः एति निषत्त इति निसत्तः नमः ते अस्तु मा आहिगुंसीः विश्वस्य मूर्धन् अधीति तिष्ठसि श्रितः समुद्रे ते हृदयम् अन्तः आयुः द्यावा पृथिवी इति द्यावा पृथिवी भुवनेषु अर्पिते इति उद्नः दत्ता उदधिमित्युदाधिं भिन्ता दिवः पर्जन्यात् अन्तरिक्षात् पृथिव्याः ततः नः वृष्ट्या अवता दिवः मूर्धा असि पृथिव्याः नाभिः ऊर्क अपाम् ओषधीनाम् विश्वायुरिति विश्वा आयुः शर्मा सप्रथा इति सा प्रथा आह नमः पथे येन ऋषयः तपसा सत्रम् आसता इन्धानाः अग्निम् सुवः आभरन्त इत्याभरन्तः तस्मिन् अहम् नीति दधे एनाके अग्निम् एतम् यम् आहुः मनवः स्तीर्ण बर्हिषमिति स्तीर्ण बर्हिषम् तम् पत्नीभिः अन्विति गच्छेम देवाः पुत्रैः भ्रातृभिरिति भ्रातृभिः उत वा हिरण्यैः नाकम् गृह्णानाः सुकृतस्येति सुकृतस्य लोके तृतीये पृष्ठे अधीति रोचने दिवः एति वाचः मध्यम् अरुहत् भुरन्युः अयम् अग्निः सत्पतिरिति सत्पतिः चेकितानः पृष्ठे पृथिव्याः निहित इति निहितः दविद्युतत् अधस्पदमित्यधः पदम् कृणुते ये पृतन्यवः अयम् अग्निः वीरतम इति वीरातमः वयोधा इति वयः धाः सहस्रियः दीप्यताम् अप्रयुच्छन्नित्यप्रयुच्छन् विभ्राजमान इति विभ्राजमानः शरीरस्य मध्ये
उपाप्रेति याता दिव्यानि धामसं प्रेति च्यवध्वम् अन्विति सं प्रेति याता अग्ने पथः देवयानानिति देवायानानि कृणुध्वम् अस्मिन् सधस्थ इति सधास्थे अधीति उत्तरस्मिन्युच्युतरस्मिन् विश्वे देवाः यजमानः च सीदत येन सहस्रम् अहसि येन अग्ने सर्ववेदसमिति सर्ववेदसं तेन इमं यज्ञं नः वः देवयान इति देवायानः यः उत्तम इत्युत तमः उदिति बुद्ध्यस्व अग्ने प्रतीति जागृहि एनम् इष्टापूर्ते इति इष्टापूर्ते समिति सृजेथा अयं च पुनः कृण्वन् त्वा पितरं युवानम् अन्वातागुंसीदित्यनो आतागुंसीत् त्वयि तन्तुम् एतम् अयं ते योनिः ऋत्विजः यतः जातः अरोचथाः तं जानन् अग्ने एति रोह अथ नः वर्धया रयिम् मम अग्ने वर्चः विहवेष्विति विहवेषु अस्तु वयं त्वा इन्धानाः तनुवं पुषेम मह्यं नमन्ता प्रदिश इति प्रादिशः चतस्रः त्वया अध्यक्षेण चधि अक्षेण पृतनाः जयेम मम देवाः विहव इति विहवे सन्तु सर्वे इन्द्रावन्त इति इन्द्रावन्तः मरुतः विष्णुः अग्निः मम अन्तरिक्षम् उरु गोपम् अस्तु मह्यं वातः पवतां कामे अस्मिन् मयि देवाः द्रविणम् एति यजन्ता मयि आशीरित्या आशीः अस्तु मयि देवहूतिरिति देवाहूतिः दैव्या होतारा वनिषन्ता पूर्वे अरिष्टाः स्याम तनुवा सुवीरा इति सुवीराः मह्यं यजन्तो मम यानि हव्या आकूतिरित्याकूतिः सत्या मनसः मे अस्तु एनः मा नीतिगां कथमत् छन अहम् विश्वे देवासः अधीति वोचत मे देवीः षडुर्वीरिति षट् उर्वीः उरु नः कृणोत विश्वे देवासः इह वीरयध्वं मा हास्महि प्रजयेति प्राजया मा तनूभिः मा रधा मा द्विषते सोमा राजन् अग्निः मन्युम् प्रतिनुदन्निति प्रतिनुदन् पुरस्तात् अदब्धः गोपा इति गोपाः परीति पाहि नः त्वम् प्रत्यञ्चः यन्तु निगुत इति निगुतः पुनः ते अमा एषां चित्तम् प्रबुधेति प्रबुध अवीति नेशत् धाता धातॄणाम् भुवनस्यायः पतिः देवम् सवितारम् अभिमातिशाहमित्यभिमाति साहम् इमं यज्ञम् अश्विना उभा बृहस्पतिः देवाः पान्तु यजमानम् न्यर्थादिति नि अर्थात् उरुव्यच इत्युरुव्यच नः महिषः शर्मा यगुंसत् अस्मिन् हवे पुरुहूत इति पुरुहूतः पुरुक्षो सः नः प्रजाया इति प्राजायै हर्यश्वेति हरि अश्वावृडया इन्द्रमा ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानादपग्गस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
జౌవనము రాయలకు పెట్టని కోట అతివ జౌవనము రాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప అతివ జౌవనము రాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప కాంతకను చూపు మేఘంబులో పలి మెరుగు కాంతుని మనంబు చీకటి పాపను కాంతకను చూపు మేఘంబులో పలి మెరుగు కాంతుని మనంబు చీకటి పాపను ఇంటి చక్కని వదన మిందు బింబము విభుని వంతకను దోయి కలువల చొక్క చేయ ఇంటి చక్కని వదన మిందు బింబము విభుని వంతకను దోయి కలువల చొక్క చేయ అతివ జౌవనము రాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప అలివేణి ధమ్మిల్ల మంధకారపు భూమి కలికిరమణునకు నే కథమొసగను అలివేణి ధమ్మిల్ల మంధకారపు భూమి కలికిరమణునకు నే కథమొసగను పొలతికి ఆహువులు పూవుని వెలకొనలు పొలసి ప్రాణేశువన పొలల తలబెనచ పొలతికి బాహువులు పూవుని వెలకొనలు పొలసి ప్రాణేశువన పొలల తలబెనచ అతివ జౌవనము రాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప
नहारीर्षः मा परेति दाहाये नः सपत्ना आहा अपेति ते भवन्तु इन्द्राग्निभ्यामिति इन्द्राग्निभ्याम् अवेति बाधामहे एतान् वसवः रुद्राः आदित्याः उपरि स्पृशमित्युपरि स्पृशं मा उग्रं छेत्तारम् अधिराजमित्यधिराजम् अक्रन् अर्वाञ्छम् इन्द्रम् अमुतः हवामहे यः गोजिदिति गोजित् धनजिदिति धनजित् अश्वजिदित्यश्वजित् यः इमं नः यज्ञम् विहव इति विहवे जुषस्व अस्या कुर्मः हरिव इति हरिवः मेदिनं त्वा अग्नेः मन्वे प्रथमस्य प्रचेतस इति प्रचेतसः यं पाञ्चजन्यमिति पाञ्चजन्यम् बहवः समिन्धत इति सम् इन्धते विश्वस्यां विशि प्रविविशिवागं समिति प्रविविशिवागं सम् ईमहे सह नः मुञ्चतो अगंहसः यस्या इदं प्राणदिति प्रानत् निमिषदिति निमिषदिति निमिषत् यत् एजति यस्या जातं जनमानं च केवलं स्तौमि अग्निं नाथितः जोहवीमि सह नः मुञ्चतु अगंहसः इन्द्रस्य मन्ये प्रथमस्य प्रचेतस इति प्रचेतसः वृत्रघ्न इति वृत्राघ्नः स्तोमा आह उपेति माम् उपागुरित्युपा आगुः यः दाशुषः सुकृत इति सुकृतः हवम् उपेति गन्ता सह नः मुञ्चतु अगंहसः यः सङ्ग्राममिति सङ्ग्रामम् नयति समिति वशी युधे यः पुष्टानि सगं सृजतीति संसृजति त्रयाणि स्तौमि इन्द्रम् नाथितः जोहवीमि
सह नः मुञ्चतु अगम्भसः मन्वे वां मित्रा वरुणेति मित्रा वरुणा तस्या वित्तम् सत्यौजसेति सत्या ओजसा दृगम्हणा यं नुदेथे इति या राजानं सरथमिति सारथम् यातः उग्रा ता नः मुञ्चतम् आगसः यः वां रथः ऋजुरश्मिरित्युर्जुरश्मिः सत्यधर्मेति सत्या धर्मा मिथु चरन्तम् उपयातीत्युपायाति दूषयन् स्तौमि मित्रा वरुणेति मित्रा वरुणा नाथितः जोहवीमि तौ नः मुञ्चतम् आगसः वायोः सवितुः विदथानि मन्महे यौ आत्मन्वदित्या आत्मन्वत् सम् ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा।